आद्यं रङ्गमिति प्रोक्तम् विमानं रङ्गसंज्ञितम्। श्रीमुष्णं वेङ्कटाद्रिं च साळग्रामं च नैमिषम्। तोयाद्रिं पुष्करं चैव नरनारायणाश्रमम्। अष्टामे मूर्तयः सन्ति स्वयं व्यक्ता महीतले। श्रीसूतः श्रीरुद्रमुखनिर्णीत मुरारिगुणसत्कथा। सन्तुष्टा पार्वती प्राह शङ्करं लोकशङ्करम्। श्रीपार्वती उवाच। श्रीमुष्णेशस्य माहात्म्यं वराहस्य महात्मनः श्रुत्वा तृप्तिर्न मे।